श्री भगवान उवाच इमं विवस्वते योगं प्रोक्तवानहमद्ययं विवस्वान् मनवे प्राह मनोरिष्वा कवे अब्रवीत् एवं परम्परा प्राप्तं इमं राजर्षयो विदुः काले नेहमाहता योगो नष्टः परन्तप वेरी गुड सा एव वायं मया ते अद्या योग प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेताद्विजानीयां त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्याहं वेद सर्वाणि न त्वं वेद परं तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सान् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सो अर्जुन तीर्थरागभयक्रोधः मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तां सदैव भजाम्यहं मम वर्तमानुवर्तन्ते मनुष्यापात सर्वशः कांक्षन्तः कर्मणां सिद्धिं यजन्ता इह देवताः चिद्ब्रह्मि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्याकर्तारमं जयन् न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा इति मां यो अभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् पूर्वैः पूर्वतरं कृतं किं कर्म किम् अकर्मेति तव योऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे अशुभान् कर्मणो ह्यापि बोधं व्यां बोधं व्यं च विकर्मणः अकर्मणश्च बोधं व्यान् गहन्ना कर्मणो गतिः कर्मण्यकर्म यः पश्येद् अकर्मणि च कर्म यः सम्बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत्
यस्य सर्वे समारंभाः काम संकल्प वर्जिताः ज्ञानाग्निदग्धकर्माणं तमाह पंडितं बुद्धाः तत्त्वा कर्म फला संगम नित्यत्रतो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तान्मा त्यक्ता सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाम्नोति किल्बिषं यद्रच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायातरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणां ब्रह्माग्नौ ब्रह्मणाम्भुतं ब्रह्मैव तेन गन्तव्यम् ब्रह्म कर्म समान्धिना एव्रिवान् दैवं नैवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञे नैवोपजुम्बति श्रोत्रादीनीन्द्रियाणि अन्ये समयनिषुजुम्बति शब्दादीन् विषयानन्य इन्द्रियाग्निषुजुम्बति सर्वाणीन्द्रियकर्माणि प्राणाकर्माणि चापरे आत्मसंयमयोगाग्नौ जुम्बति ज्ञानदीपिते ब्रह्मयज्ञस्ततो यज्ञ जुह्वति प्राणं प्राणे अपानं तथान्तरे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञपित्तकल्मषाः यज्ञशिष्टामृतं भोजो यान्ति ब्रह्म सनातनं नायं लोके अस्य यज्ञस्य कुतोऽन्यकुरुसत्तमा एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्षसे एवं ज्ञात्वा ज्ञाने परे समाप्यते तद्विद्धे प्रणिपातेन परे प्रश्नेन सेवयेन् उपादेच्छन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषानि द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृद्धिनं सन्तरिष्यसि यथाधांसि समिद्धो अग्निर्
भस्म सात कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्म सात कुरुते तथा नहि ज्ञानेन सदृशम् पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनिविन्दति श्रद्धा बाल्लभते ज्ञानं तत्परसंयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अन्यश्चाश्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगा loudly tasmad adnyana sambhutam vrittham jnana sinatmanah cittvainam samshayam yogam atishtho tittham bharata iti shri mahabharate satasahasriyam samhitayam vayasikyam bhishma parvani श्रीमद्भगवद्गीतासूपनिषद्।